ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। यदा तु पुनः ब्रह्मज्ञानादेव अज्ञाननिवृत्त्यभ्युपगमः तदा रज्ज्वां दण्डभ्रमेण सर्पभ्रमतिरोधानवत् अधिष्ठानज्ञानाभावेऽपि जाग्रद्भ्रमेण स्वप्नभ्रमतिरोभावोपपत्तेः ब्रह्मचैतन्यमेव स्वप्नाध्यासाधिष्ठानमिति पक्षेऽपि न कश्चित् दोषः। स्वप्नाध्यासस्य अधिष्ठानं किम् इत्यत्र पक्षद्वयं प्रस्तुतं। प्रथमः पक्षः जीवचैतन्यम् एव स्वाप्नाध्यासस्य अधिष्ठानम् इति। तस्मिन् पक्षे मूलाज्ञानात् अन्यत् अवस्थाज्ञानम् इति किञ्चित् अभ्युपगतमासीत्। तत् अवस्थाज्ञानं जाग्रज्ञानेन नश्यति। तस्मिन् पक्षे यावन्ति ज्ञानानि तावन्ति अज्ञानानि इति स्वीकृतमासीत्। इदानीम् अपरः पक्षः। अस्मिन् पक्षे ब्रह्मचैतन्यम् एव स्वाप्नाध्यासस्य अधिष्ठानम् इति स्वीक्रियते। ब्रह्मचैतन्यम् इत्युक्ते मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यम्। मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यं यत् जाग्रत्प्रपञ्चस्य अधिष्ठानं, जाग्रत् अध्यासस्य अधिष्ठानं, तदेव स्वाप्नाध्यासस्याप्यधिष्ठानमिति स्वीक्रियते। अस्मिन् पक्षे कः विशेषः इति चेत् एकमेव अज्ञानम् इति स्वीक्रियते। पूर्वः पक्षः नानाज्ञानपक्षः आसीत्। अस्मिन् पक्षे एकमेव अज्ञानम् इति स्वीक्रियते। तत् एकमेव अज्ञानं कदा नश्यति इति चेत् ब्रह्मज्ञानादेव नश्यति इति अभ्युपगमः। ब्रह्मज्ञानापेक्षया अन्यत् किमपि ज्ञानम् अज्ञानं न नाशयति। एवं चेत् जाग्रदवस्था कथमुपपद्यते इति वक्तव्यं भवति। यदि स्वप्नाध्यासप्रयोजकम् अज्ञानं न नश्यति तर्हि
जाग्रदवस्था कथमुपपद्यते? स्वाप्नाध्यासस्य अपगमः जाग्रत्प्रपञ्चस्य प्रतीतिश्च कथम् उपपद्यते इति चेत् तत्र एवम् उपपाद्यते। रज्ज्वां दण्डभ्रमेण सर्पभ्रमतिरोधानवत्। अस्मिन् पक्षे वस्तुतः स्वप्नाध्यासस्य नाशः न भवति, स्वप्नाध्यासस्य तिरोधानपूर्वकं जाग्रदध्यासो भवति इत्यभ्युपगम्यते। यथा क्वचित् केनचित् सर्पः दृश्यते, रज्जौ सर्पः दृश्यते, कञ्चित् समयानन्तरं तेन तत्रैव अन्यः कोऽपि पदार्थः दृश्यते। तत्र अयं सर्पः इति प्रतीतिर्नास्ति। कञ्चित् कालानन्तरम् अयं दण्डः इति प्रतीतिर्भवति। वस्तुतः सः सर्पोऽपि न दण्डोऽपि न, वस्तुतः सा रज्जुः। किन्तु पूर्वम् अयं सर्पः इति भ्रमः आसीत्। तदनन्तरं कञ्चित् कालानन्तरं तस्यैव भ्रमान्तरमुत्पद्यते, अयं दण्डः इति। तदा किमभूदित्युक्ते तत्र अधिष्ठानज्ञानेन सर्पस्य नाशः नाभूत्, अधिष्ठानज्ञानेन अध्यस्तस्य सर्पस्य बाधः न अभूत्। किन्तु यदा उत्तरः भ्रमो जायते तदा पूर्वस्य भ्रमस्य तिरोधानं भवति, अभिभवो भवति इति स्वीक्रियते। तदेव इहाभिहितं दण्डभ्रमेण सर्पभ्रमतिरोधानवत्। दण्डभ्रमेण सर्पभ्रमस्य तिरोधानमात्रं भवति, न तु बाधः। तथैव अस्मिन् पक्षे अधिष्ठानज्ञानाभावेपि यदा स्वप्नावस्था अपगच्छति तदा अधिष्ठानज्ञानं नास्ति। अधिष्ठानज्ञानेन स्वप्नावस्थाप्रयोजकम् अज्ञानं न नश्यति, अज्ञानं तथैव तिष्ठति। किन्तु तत्र किं भवति इति चेत् अन्यः कोऽपि भ्रमो जायते, जाग्रद्भ्रमः जायते। जाग्रद्भ्रमेण स्वप्नभ्रमतिरोभावोपपत्तेः यदा जाग्रद्भ्रमः जायते तदा स्वप्नभ्रमस्य तिरोधानं भवति। वस्तुतः स्वप्नभ्रमः तथैव अस्ति, किन्तु अन्येन भ्रमेण तस्य तिरोधानं कृतं भवति। यथा एकं कञ्चित् वस्त्रमत्र अस्ति, तस्य वस्त्रस्य अपनयनं विनैव तस्मादुपरि अन्यत् वस्त्रं धार्यते चेत् तत् पूर्वं विद्यमानं वस्त्रं तथैव तिष्ठति, किन्तु तस्य तिरोधानं भवति। तथैव जाग्रद्भ्रमः अस्ति, तत् नष्टं न, किन्तु तस्य तिरोधानं कृतं भवति अन्येन भ्रमेण इत्यभ्युपगमः। तिरोभावोपपत्तेः एवं अस्मिन् पक्षे अवस्थान्तरप्राप्तिः उपपादिता भवति। ब्रह्मचैतन्यम् एव स्वप्नाध्यासाधिष्ठानम् इति पक्षेपि न कश्चित् दोषः। एवं ब्रह्मचैतन्यमेव इत्युक्ते मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यम् इत्यभिप्रायः। मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यम् एव
स्वप्नाध्यासस्यापि अधिष्ठानं यथा जाग्रदध्यासस्य तदेवाधिष्ठानं भवति तथैव स्वप्नाध्यासस्यापि तदेवाधिष्ठानम् इति अस्मिन् पक्षे कोऽपि दोषः नास्ति। एवं पक्षद्वयं मतभेदेन उपपादितं भवति। इदानीम् आचार्यैः तस्मात् पूर्वमेव प्रतिजीवं स्वप्नाध्यासासाधारण्यं तु मनोगतवासनानाम् असाधारण्यादेव। इदानीं किञ्चित् चोद्यं भवति। यदि ब्रह्मचैतन्यम् एव स्वाप्नाध्यासस्य अधिष्ठानं तर्हि ब्रह्मचैतन्यं तु सर्वान् प्रति समानं भवति, साधारणं भवति। एवं सति स एव स्वाप्नाध्यासः सर्वेषामपि अनुभवपथं यायात्। इत्युक्ते मया यत् स्वप्नं दृश्यते तदेव मया यः स्वप्नो दृश्यते स एव स्वप्नः अन्यैरपि दृष्टो भवेत्। किन्तु तथा न भवति। मया यः स्वप्नो दृश्यते सः अन्यैः न दृश्यते। अन्यैस्तु अन्यः एव स्वप्नो दृश्यते। एवं सति स्वाप्नाध्यास असाधारण्यम् इति यद्वर्तते तस्योपपादनं कथं भवितुमर्हति इति प्रश्नः। तत्र इत्थं समाधानं ब्रूते। प्रतिजीवं स्वप्नाध्यासासाधारण्यं, प्रतिजीवं स्वप्नाध्यासस्य असाधारण्यं कथं भवति? मनोगतवासनानाम् असाधारण्यादेव। यद्यपि अधिष्ठानं सर्वेषां साधारणं भवति तथापि मनोगतवासनानाम् असाधारण्यं वर्तते। मम मनसि या वासना वर्तते सा एव वासना अन्यस्यापि मनसि न स्यात्। मनोगतवासनाकृतम् असाधारण्यं स्वप्ने वर्तते। तस्मात् यद्यपि ब्रह्मचैतन्यं सर्वेषामपि साधारणं भवति तथापि वासनाभेदवशात् प्रतिजीवं स्वप्नाध्यासस्य असाधारण्यं सिद्ध्यति इति समाधानम् अभिप्रेतं भवति। इदानीं कश्चन तृतीयोऽपि पक्षः आचार्यैरुपस्थाप्यते। तृतीयः पक्षः इत्युक्ते मनोवच्छिन्नं ब्रह्मचैतन्यम् एव अधिष्ठानम् इति। पूर्वं ब्रह्मचैतन्यम् अधिष्ठानम् इति द्वितीयः पक्षः अभिहितः आसीत्। तत्र यद् ब्रह्मचैतन्यमुक्तं तत् मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यम् इति। मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यं सर्वान् प्रति साधारणं भवति। किन्तु मनोवच्छिन्नं ब्रह्मचैतन्यं
सर्वान् प्रति साधारणं न भवति, सर्वेषां साधारणं न भवति। मम मनसि यद् ब्रह्मचैतन्यम् अस्ति तत् मम मनसि एव, मम मनःप्रदेशे एव वर्तते, अन्येषां मनःप्रदेशे नास्ति इति तत्र साधारणत्वं नास्ति। एवं प्रतिजीवं स्वप्नभेदः अस्मिन् पक्षे अनायासेन उपपादयितुं शक्यते इति अयं पक्षः आश्रीयते। पूर्वस्मिन् पक्षे यद्यपि मनोगतवासनानाम् असाधारण्यात् इति प्रतिजीवं स्वप्नभेदः उपपादितः, किन्तु तस्मिन् कश्चन क्लेशो वर्तते, तथा उपपादने कश्चन क्लेशो वर्तते। कुतः? यदि अधिष्ठानं समानं तर्हि भेदः कथं भवति, प्रतिजीवं भेदः कथं भवति इति शंका कस्यचित् स्यात्। यद्यपि वासनानाम् अनेकत्वं, यद्यपि वासनानां भेदो वर्तते, तथापि कथं भेदः उपपाद्यते इति शंका स्यात्। तस्य परिहारार्थम् अयं पक्षः आश्रीयते। मनोवच्छिन्नं ब्रह्मचैतन्यम् एव अधिष्ठानम् इति, न तु मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानं, किन्तु मनोवच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानम् इति तृतीयः पक्षः। अयं पक्षः पूर्वं नोक्तः, पूर्वं तु पक्षद्वयमेव उक्तमासीत्, अयं तृतीयः पक्षः। एतस्मिन्नपि पक्षे अवस्थाज्ञानस्य आवारकत्वाङ्गीकारात् न काप्यनुपपत्तिः। यदि मनोवच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानमिति स्वीक्रियते, तर्हि मनोवच्छिन्नं ब्रह्मचैतन्यं जागृदवस्थायाम् अस्माकं प्रत्यक्षं भवति। यद्यपि मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यम् अस्माकं प्रत्यक्षं नास्ति, तथापि मनोवच्छिन्नं ब्रह्मचैतन्यम्, अंतःकरणावच्छिन्नं ब्रह्मचैतन्यं जागृदवस्थायाम् अस्माकं प्रत्यक्षं वर्तते, साक्षिरूपेण तत् प्रत्यक्षं वर्तते, अपरोक्षं वर्तते इति कृत्वा तस्य अधिष्ठानत्वं कथं भवति? यत् अज्ञानेन आवृतं तस्यैव अधिष्ठानत्वं युज्यते इति कृत्वा मनोवच्छिन्नस्य ब्रह्मचैतन्यस्य अधिष्ठानत्वं कथम् उपपाद्यते इति चेत्, अत्र भूयोऽपि अवस्थाज्ञानं स्वीक्रियते। तृतीयपक्षे भूयोऽपि अवस्थाज्ञानं स्वीक्रियते। द्वितीयपक्षे मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानम् इत्यस्मिन् पक्षे अवस्थाज्ञानं न अपेक्षितं, तत्र मूलाज्ञानेनैव निर्वाहो भवति, किन्तु अस्मिन् पक्षे अवस्थाज्ञानम् आश्रयणीयं भवति। एतस्मिन्नपि पक्षे अवस्थाज्ञानस्य आवारकत्वाङ्गीकारात् अवस्थाज्ञानस्य ब्रह्मचैतन्यावारकत्वम् अङ्गीक्रियते। ब्रह्मचैतन्यावारकत्वम् इत्युक्ते मनोवच्छिन्नस्य ब्रह्मचैतन्यस्य आवारकत्वम् अवस्थाज्ञानस्य अङ्गीक्रियते। तस्मादत्रापि कापि अनुपपत्तिर्नास्ति। अत एव शास्त्रेषु क्वचित् क्वचित् तथा व्यपदेशः। अतः एव अस्मादेव हेतोः मनोवच्छिन्नं ब्रह्मचैतन्यम् एव अधिष्ठानम् इति कश्चित् क्वचित् उपपाद्यते इत्येव हेतोः क्वचित् क्वचित् तथा व्यपदेशः शास्त्रेषु, शास्त्रेषु इत्युक्ते भाष्यादिषु
क्वचित् क्वचित् तथा व्यपदेशः दृश्यते। मनोवच्छिन्नं ब्रह्मचैतन्यं अधिष्ठानम् इति क्वचित् व्यपदेशः दृश्यते। इदानीम् अस्मिन्नेव पक्षे इत्युक्ते प्रथमपक्षे तृतीयपक्षे च। द्वितीयपक्षे अयं दोषः न स्यात्, वक्ष्यमाणः दोषः द्वितीयपक्षे नास्ति, किन्तु प्रथमपक्षे तृतीयपक्षे च यदा मनोवच्छिन्नं जीवचैतन्यं वा मनोवच्छिन्नं ब्रह्मचैतन्यं वा अधिष्ठानम् इत्युच्यते, तदा वक्ष्यमाणस्य दोषस्य आशंका भवति। ननु मनोवच्छिन्नचैतन्यस्य अधिष्ठानत्वे अहं गजः इत्याद्यहङ्कारसामानाधिकरण्येन गजप्रतीतिः स्यात्। इदं रजतम् इति शुक्तिसामानाधिकरण्येन रजतप्रतीतिवत् न तु अयं गजः इति। ब्रह्मचैतन्यस्य अधिष्ठानत्वपक्षे अपि गज इत्याकारैव प्रतीतिः स्यात्, न तु अयं गजः इति। तत्रापि इदङ्कारास्पदीभूतबाह्यार्थाभावस्य समानत्वादिति चेत् इति पूर्वपक्षः। अत्र किञ्चिदवगन्तव्यं भवति। इदं रजतम् इति स्थले अध्यासात् पूर्वं किमस्ति इति चेत् इयं शुक्तिः इति प्रतीतिर्भवति कस्यचित्। इयं शुक्तिः इत्यत्र अंशद्वयं वर्तते। इदमंशः शुक्त्यंशः इति। अधिष्ठाने अंशद्वयं वर्तते, इदमंशः शुक्त्यंशः इति। तत्र इदमंशस्य आवरणं न भवति, केवलस्य शुक्त्यंशस्य आवरणं भवति। शुक्तौ वर्तमानम् अज्ञानं शुक्त्यंशम् आवृणोति। वस्तुतः एवमपि वक्तुं न शक्यते। वस्तुतः कथं वक्तव्यम् इति चेत् तत्र चैतन्यं वर्तते। तत् चैतन्यं यद्यपि एकमेव, तथापि तत्र अवच्छेदकद्वयं वर्तते। एकम् इदमंशावच्छिन्नं चैतन्यम्, अपरं शुक्त्यंशावच्छिन्नं चैतन्यम् इति वक्तुं शक्यते। एवं सति इदमंशः चैतन्यस्य अवच्छेदको भवति, शुक्त्यंशोऽपि चैतन्यस्य अवच्छेदको भवति। तत्र अज्ञानं शुक्त्यंशावच्छिन्नं चैतन्यम् आवृणोति, इदमंशावच्छिन्नं चैतन्यम् अज्ञानं न आवृणोति। अत्र किञ्चित् स्मर्तव्यमस्माभिः। तत् किमिति चेत् अज्ञानं चैतन्यमेव आवृणोति इति। अज्ञानं जडं न आवृणोति।
तस्मात् अज्ञानं किम् आवृणोति इति चेत् शुक्त्यंशावच्छिन्नं चैतन्यम् आवृणोति इति अभ्युपगम्यते। एवं सति किं भवति? शुक्त्यंशावच्छिन्नं चैतन्यं यद् अज्ञानम् आवृणोति तदेव अज्ञानं रजताकारेण परिणमते इति अस्माकं प्रक्रिया। तत्र शुक्त्यंशावच्छिन्न चैतन्यावारकं यदज्ञानं वर्तते तदेव रजताकारेण परिणमते इति कृत्वा तदेव अज्ञानं रजताध्यासस्य कारणं भवति इत्यभ्युपगमः। तस्मादेव रजतज्ञानेन अध्यासस्य निवृत्तिर्भवति। तत्र शुक्त्यंशज्ञानेन अध्यासस्य निवृत्तिर्न भवति। शुक्त्यंशस्तु अध्यासकालेपि ज्ञात एव तिष्ठति, किन्तु रजतांशज्ञानेन अध्यासस्य निवृत्तिर्भवति। यस्य ज्ञानेन अध्यासस्य निवृत्तिर्भवति तदेव अध्यासस्य अधिष्ठानम् इत्युच्यते। यस्य ज्ञानेन अध्यासस्य निवृत्तिर्भवति तदेव अध्यासस्य अधिष्ठानम् इति व्यवह्रियते। इत्युक्ते अत्र अस्मिन् दृष्टान्ते अध्यासस्य अधिष्ठानं किम् इति चेत् शुक्त्यंशावच्छिन्नं चैतन्यम् अध्यासस्य अधिष्ठानम् इति वक्तुं शक्यते। शुक्त्यंशावच्छिन्नं चैतन्यम् अध्यासस्य अधिष्ठानम् इति। इत्युक्ते यः अंशः यदवच्छेदेन चैतन्यम् आवृतं भवति, यदवच्छेदेन चैतन्यम् आवृतं भवति तदवच्छेदेन चैतन्यम् अधिष्ठानं भवति। तत्र यः यदवच्छेदेन चैतन्यम् अनावृतं तिष्ठति सः अवच्छेदकः तस्मिन् अध्यासे प्रतीयते। यथा अत्र दृष्टान्ते इदमंशः अनावृतस्तिष्ठति, इदमंशावच्छिन्नं चैतन्यम् अनावृतं तिष्ठति इति कृत्वा सः इदमंशः अध्यासे परिस्फुरति, अध्यासे भासते। तस्मादेव इदं रजतम् इत्यस्माकं प्रतीतिर्भवति। तस्य इदमंशः इदं रजतम् इत्यत्र यः इदमंशो वर्तते सः कुतः आगतः इति चेत् सः तत्र पूर्वमेव अस्ति। इदमंशः अध्यस्तो नास्ति, इदमंशः तत्रैव अस्ति, अनावृतः अस्ति। सः इदमंशः अध्यस्तरजतसामानाधिकरण्येन प्रतीयते। अध्यस्तरजतसामानाधिकरण्येन तत्र वर्तमानः इदमंशः प्रतीयते। तस्मादेव अस्माकम् इदं रजतम् इति प्रतीतिर्भवति। तत्र इदमंशः अध्यस्तो नास्ति, रजतांशः एव अध्यस्तः इति अस्माकम् अभ्युपगमः। एवं सति यत्र अध्यासो भवति तत्र वर्तमानः
यः सामान्यांशो वर्तते, अनध्यस्तः अनावृतः सामान्यांशो वर्तते, सः अध्यासे सामानाधिकरण्येन प्रतीयते इति वक्तुं शक्यते। यथा तत्र शुक्तिरजतस्थले इदमंशः सामान्यांशः इत्युच्यते, शुक्त्यंशः विशेषांशः, सामान्यांशः इत्युक्ते इदमंशः शुक्त्या सह अपि प्रतीयते, रजतेन सह अपि प्रतीयते। इयं शुक्तिः इत्यत्रापि इदमंशः प्रतीयते, इदं रजतम् इति प्रतीतावपि इदमंशः प्रतीयते इति कृत्वा इदमंशः सामान्यांशः इत्युच्यते। इत्युक्ते यत्र अध्यासो भवति तत्र कश्चन सामान्यांशः अनावृतस्तिष्ठति, सः सामान्यांशः अध्यस्तेन विशेषांशेन सह सामानाधिकरण्येन प्रतीयते इति वक्तुं शक्यते। तथैव अयं दृष्टान्तः। इदानीं दार्ष्टान्ते किमायाति इति चेत् अत्र सिद्धान्तिना किमुक्तमासीदिति चेत् मन अवच्छिन्नं चैतन्यं स्वाप्नपदार्थस्य अधिष्ठानम् इति। दृष्टान्तस्थले शुक्त्यवच्छिन्नं चैतन्यं स्वाप्नाध्यासस्य शुक्त्यवच्छिन्नं चैतन्यं रजताध्यासस्य अधिष्ठानम् इति दृष्टान्तः। अत्र दार्ष्टान्ते किं मन अवच्छिन्नं चैतन्यं गजादि अध्यासस्य अधिष्ठानम् इति। स्वाप्न गजादि अध्यासस्य, गजः इति दृष्टान्तत्वेन स्वीक्रियते, स्वाप्न गजादि अध्यासस्य मन अवच्छिन्नं चैतन्यम् अधिष्ठानम् इति। तत्र एवं चोद्यं भवति, यदि मन अवच्छिन्नं चैतन्यम् अधिष्ठानं तर्हि तत्र अयं गजः इति प्रतीतिर्न भवेत्। कुतः इति चेत् यत् मनो वर्तते, मनः अस्माकं कथं प्रतीयते, अहम् इति। अन्तःकरणं जाग्रदवस्थायाम् अहम् इत्येव ज्ञायते अस्माभिः। अहम् इति प्रत्ययस्य विषयो भवति अन्तःकरणम्। यदि अन्तःकरणम् अहम् इति प्रत्ययस्य विषयो भवति, अथवा अन्तःकरणावच्छिन्नं चैतन्यम् अहम् इति प्रत्ययस्य विषयो भवति, तर्हि तस्मिन् अध्यस्यमानोऽपि गजः अहम् इत्येव प्रतीयेत। यथा शुक्तौ अध्यस्यमानं रजतम् इदम् इति प्रतीयते, तथैव अन्तःकरणे अध्यस्यमानं रजतम् अहम् इति प्रतीयेत, न तु अयम् इति चोद्यम्। ननु मनोवच्छिन्न चैतन्यस्य अधिष्ठानत्वे, यदि मनोवच्छिन्नं चैतन्यम् अधिष्ठानं तर्हि अहं गजः इत्यादि अहंकार सामानाधिकरण्येन गजप्रतीतिः स्यात्। तर्हि अहंकार सामानाधिकरण्येन इत्युक्ते अहं त्वसामानाधिकरण्येन, अहमंश सामानाधिकरण्येन गजप्रतीतिः स्यात्, अहं गजः इति। कुतः इत्युक्ते तच्चैतन्यम् अहम् इति प्रतीतियोग्यं भवति अहंकारावच्छिन्नत्वात्।
तत्र अहङ्कारे अहमंशः वर्तते। यथा शुक्तौ इदमंशो वर्तते तथैव अहङ्कारे अहमंशः वर्तते इति कृत्वा अहमंशः वर्तते तत्र इदमंशः नास्त्यति। तत्र इदमंशः नास्ति। इदम् इति अहङ्कारस्य प्रतीतिर्न भवति। तस्मात् तत्र अयं गजः इति प्रतीतिः न स्यात्। प्रत्युत अहं गजः इत्येव प्रतीतिः स्यात्। इदं रजतम् इति शुक्तिसामानाधिकरण्येन रजतप्रतीतिवत्। इदं रजतम् इति शुक्तिसामानाधिकरण्येन। शुक्तिसामानाधिकरण्येन इत्युक्ते शुक्तेः इदमंशसामानाधिकरण्येन इत्यभिप्रायः। शुक्तेः इदमंशसामानाधिकरण्येन रजतप्रतीतिवत्। न तु अयं गजः इति। अयं गजः इति प्रतीतिः उपपादयितुं न शक्यते। कुतः? तत्र अधिष्ठाने अहमंशः इदमंशः नास्ति। अधिष्ठानभूतस्य चैतन्यस्य अवच्छेदकत्वेन इदमंशः नास्ति, अहमंशः एव अस्ति इति कृत्वा तत्र अयं गजः इति प्रतीतिः उपपादयितुं न शक्यते इति चोद्यम्। इति मनोवच्छिन्नचैतन्यस्य अधिष्ठानत्वे दोषः प्रदर्शितो भवति। इदानीं ब्रह्मचैतन्यस्य अधिष्ठानत्वे अन्यः कश्चन दोषः भवति। अयं दोषः न स्यात्। तत्र अहं गजः इति प्रतीतिर्न स्यात्, किन्तु अन्यः दोषः भवति। यदि मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानमिति स्वीक्रियते इत्युक्ते द्वितीयपक्षे दोषः उच्यते। ब्रह्मचैतन्यस्य अधिष्ठानत्वपक्षे अपि गजः इत्याकारा एव प्रतीतिः स्यात्, न तु अयं गजः इति। ब्रह्मचैतन्यस्य अधिष्ठानत्वपक्षे अपि यदि ब्रह्मचैतन्यमेव अधिष्ठानम् इति स्वीक्रियते इत्युक्ते मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानमिति स्वीक्रियते, तस्मिन् पक्षे तत्र अधिष्ठानस्य अवच्छेदकत्वेन इदमंशोऽपि नास्ति, अहमंशोऽपि नास्ति। मूलाज्ञानावच्छिन्नं यद् ब्रह्मचैतन्यं वर्तते तत्र इदमंशोऽपि नास्ति, अहमंशोऽपि नास्ति। तस्मात् तत्र अयं गजः इत्यपि प्रतीतिर्भवितुं नार्हति, अहं गजः इत्यपि प्रतीतिर्भवितुं नार्हति इति कृत्वा गजः इत्याकारा एव प्रतीतिः स्यात्। तत्र गजः इत्येव प्रतीतिः स्यात्। तत्र अयं गजः अहं गजः इति इदमंशस्य वा अहमंशस्य वा सामानाधिकरण्येन प्रतीतिर्न भवितुमर्हति इत्ययं दोषः। न तु अयं गजः इति। तत्रापि अयं गजः इति प्रतीतिः उपपादयितुं न शक्यते। तत्रापि इदङ्कारास्पदीभूतबाह्यार्थाभावस्य समानत्वादिति चेत् तत्रापि इत्युक्ते मूलाज्ञानावच्छिन्ने ब्रह्मचैतन्ये अपि इदङ्कारास्पदीभूतबाह्यार्थ अभावस्य इदङ्कारास्पदीभूतः बाह्यार्थः यथा शुक्त्यादिकं शुक्त्यादिबाह्यार्थः तत्र नास्ति। अधिष्ठानचैतन्यस्य अवच्छेदकत्वेन इदङ्कारास्पदीभूतः बाह्यार्थः मूलाज्ञानावच्छिन्ने ब्रह्मचैतन्ये नास्ति इति अयमंशः अस्मिन् पक्षेपि समानः।
समानत्वात् बाह्यार्थाभावस्य समानत्वात् अयमंशः तृतीये पक्षेपि समानः। तृतीये पक्षे भेदः द्वितीये पक्षे भेदः कः इति चेत् अस्मिन् पक्षे अहमर्थोऽपि नास्ति। प्रथमे तृतीये च पक्षे अहमर्थः अस्ति। कुतः? तत्र अन्तःकरणावच्छिन्नं चैतन्यमधिष्ठानमित्युक्तम्। यदि अन्तःकरणावच्छिन्नं चैतन्यम् अधिष्ठानमिति स्वीक्रियते तर्हि तस्य चैतन्यस्य अवच्छेदकत्वेन अहमर्थः अस्ति। अत्र तु अहमर्थोऽपि नास्ति, इदमर्थोऽपि नास्ति। पूर्वस्मिन् पक्षे अहमर्थः अस्ति, इदमर्थः नास्ति। अस्मिन् पक्षे अहमर्थोऽपि नास्ति, इदमर्थोऽपि नास्ति। तस्मात् इदमर्थाभावः अस्मिन् पक्षे समानः। अहमर्थाभावः अस्मिन् पक्षे विशेषः। इति चेत् तत्र सिद्धान्ती ब्रूते न एवं न। आद्ये पक्षे अहंकारस्य शुक्तिवदधिष्ठानावच्छेदकत्वात् शुक्तिवदधिष्ठानावच्छेदकत्वादिति पाठः साधीयात्। क्वचित् अधिष्ठानानवच्छेदकत्वादित्यस्ति। तत्र नकारः एकः न शब्दः अधिकः क्वचित् पठितो वर्तते। कथमस्ति भवतां पुस्तके? स एव पाठः साधीयाम्। आद्ये पक्षे इत्युक्ते मनोवच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानमिति पक्षे अहंकारस्य अहंकारांशो यः वर्तते, अहमंशः वर्तते, तत्र अधिष्ठानस्य अवच्छेदकः यः अहंकारः वर्तते, अहंकारः इत्युक्ते अहमंशः, सः अहमंशः शुक्तिवत् अधिष्ठानावच्छेदको भवति। यथा शुक्त्यंशः शुक्तिरजतस्थले यथा शुक्त्यंशः अधिष्ठानस्य अवच्छेदकत्वेन स्वीकृतः। शुक्त्यंशः तत्र शुक्तिरजतस्थले कथं स्वीक्रियते इति चेत् शुक्त्यंशावच्छिन्नं चैतन्यम् अधिष्ठानम् इति स्वीकृतम्। इदमंशावच्छिन्नं चैतन्यम् अधिष्ठानमिति न स्वीक्रियते। इत्युक्ते इदमंशः अधिष्ठानस्य अवच्छेदको न भवति, किन्तु शुक्त्यंशः अधिष्ठानस्य अवच्छेदकः इत्युच्यते। शुक्त्यंशः अधिष्ठानस्य अवच्छेदकः इत्युक्ते शुक्त्यंशावच्छिन्नं चैतन्यम् अधिष्ठानम् इत्यभिप्रायः। शुक्त्यंशावच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानम् इति। तस्मादेव शुक्तिज्ञानेन शुक्त्यंशज्ञानेन अध्यासस्य निवृत्तिर्भवति इति युक्तिः। तथैव तत्र इदमंशावच्छिन्नं चैतन्यम् अधिष्ठानं न भवति, किन्तु तद्विलक्षणतया अत्र किं भवति इति चेत् अहमंशावच्छिन्नं चैतन्यम् अधिष्ठानं भवति। तत्र इदमंशावच्छिन्नं चैतन्यम् अधिष्ठानं न भवति। शुक्त्यंशावच्छिन्नमेव चैतन्यं तत्र अधिष्ठानं भवति, किन्तु अत्र स्वप्नाध्यासे स्वप्नगजाद्यध्यासे अहमंशावच्छिन्नं चैतन्यम्
अध्यासस्य अधिष्ठानं भवति। इत्युक्ते तत्र अहमंशः आवृतो भवति। यः अंशः आवृतो भवति सः एव अधिष्ठानं भवितुमर्हति। अत्र अहमंशः इत्युक्ते अहमंशावच्छेदेन चैतन्यम् आवृतं भवति। तस्मादेव अहमंशावच्छिन्नं चैतन्यम् अध्यासस्य अधिष्ठानम् इत्युच्यते। तस्मात् अहमंशस्य अध्यासे प्रतीतिर्नास्ति। यस्य आवृत्तिर्भवति तस्य अध्यासे प्रतीतिर्न भवति। इयं शुक्तिः न इदं रजतम् इत्यत्र इदमंशः आवृतः नासीत् इत्युक्ते इदमंशावच्छेदेन चैतन्यम् आवृतं नासीत् इति कृत्वा तत्र इदमंशस्य अध्यासे प्रतीतिर्जायते। अध्यासे इदमंशः प्रतीयते। किन्तु तद्वैलक्षण्येन अत्र अहमंशस्य आवृतत्वात् अध्यासे तस्य प्रतीतिर्न भवति। अपि च आवृतत्वात् अहमंशावच्छिन्नं चैतन्यम् अध्यासस्य अधिष्ठानं भवति। यत् आवृतं भवति तदेव अधिष्ठानं भवितुमर्हति। अहमंशावच्छिन्नं चैतन्यम् अत्र आवृतं भवति, तस्मात् तत् अधिष्ठानम् इत्युच्यते। न आद्ये पक्षे अहंकारस्य शुक्तिवत् अधिष्ठानावच्छेदकत्वात् अहमंशः अस्मिन् अत्र स्वाप्नाध्यासे अहमंशः शुक्तिवत् अधिष्ठानावच्छेदको भवति। तस्मात् शुक्तिरजतम् इतिवत् अहं गजः इति न भ्रमाकार प्रसंगः। दृष्टान्तस्थले शुक्तिरजतम् इति प्रतीतिर्न भवति। तत्र शुक्त्यंशसामानाधिकरण्येन रजतप्रतीतिर्न भवति। यदि शुक्त्यंशसामानाधिकरण्येन रजतप्रतीतिर्भवति तर्हि शुक्तिरजतम् इति प्रतीतिः स्यात्। तादृशी प्रतीतिर्न भवति। तथैव तत् कथमिति चेत् तत्र आवृतः अंशः अध्यासेन प्रतीयते। यः अधिष्ठानभूतः आवृतः अंशः अस्ति अधिष्ठानस्य अवच्छेदकीभूतः आवृतः अंशः अध्यासेन प्रतीयते। तस्मात् शुक्तिरजतम् इति प्रतीतिर्न भवति। तथैव अत्र दार्ष्टान्ते अहं गजः इति भ्रमाकारप्रसङ्गः नास्ति। कुतः? अहमंशः आवृतो भवति। अहमंशः अत्र अधिष्ठानावच्छेदकः। अधिष्ठानावच्छेदकत्वात् सः अंशः आवृतस्तिष्ठति इति कृत्वा तस्य अध्यासे प्रतीतिर्नास्ति। तस्मादेव अहं गजः इति प्रतीतिः न भवितुमर्हति। अहम् इति ज्ञानस्य इव शुक्तिरिति ज्ञानस्य एव भ्रमविरोधित्वात्। तत् कथम् अवगम्यते इति चेत् दृष्टान्ते शुक्त्यवच्छिन्नं चैतन्यम् अधिष्ठानम् इति कथम् अवगम्यते इति चेत् इयं शुक्तिः इति ज्ञानम् अध्यासविरोधी भवति। तत्र शुक्त्यंशस्य ज्ञानम् अध्यासविरोधी भवति। तस्मादेव शुक्त्यंशावच्छिन्नं चैतन्यम् अधिष्ठानम् इत्युच्यते। इत्युक्ते यस्य ज्ञानेन अध्यासस्य निवृत्तिर्भवति
तदवच्छिन्नं चैतन्यमेव अध्यासस्य अधिष्ठानमित्युच्यते। तथैव अत्र स्वाप्नाध्यासस्थले अहम् इति ज्ञानं स्वाप्नाध्यासस्य विरोधी भवति। यदा अहमयम् इति ज्ञानं भवति, अहं मनुष्यः इति ज्ञानं भवति, तदा स्वाप्नाध्यासो निवर्तते इत्यस्माकम् अनुभवः। तस्मात् अत्र अहमंशावच्छिन्नं चैतन्यम् अधिष्ठानस्य अधिष्ठानम् इति अवगतं भवति। अहम् इति ज्ञानस्य इव दार्ष्टान्ते यथा अहम् इति ज्ञानम् अध्यासविरोधी भवति, तथा शुक्तिरिति ज्ञानस्य एव भ्रमविरोधित्वात् दृष्टान्तस्थले शुक्तिरिति ज्ञानं भ्रमविरोधी भवति। इदमंशस्य च भ्रमाविरोधिनः एव तत्र भानाभ्युपगमात् दृष्टान्तस्थले शुक्तिरजतस्थले इदमंशः भ्रम अविरोधी भवति। इत्युक्ते इदमंशस्य ज्ञानं भ्रम अविरोधी भवति। तत्र भानाभ्युपगमात्, तत्र भानं तत्र अभ्युपगम्यते। स्वप्ने तु गजः इत्याकारवत् अयमित्याकारोऽपि कल्प्यते एव। यदि स्वप्ने अहम् इति अहंकारावच्छिन्नं चैतन्यम् अधिष्ठानं भवति, तथापि अयं गजः इति प्रतीतिः कथमुपपादितं भवति इति वक्तव्यं भवति। कुतः इति चेत् तत्र इदमंशोऽपि नास्ति खलु। अहमंशः तत्र आवृतस्तिष्ठति इत्यस्माभिरुक्तम्। किन्तु तत्र इदमंशः कुतः आगच्छति? तत्र इदमंशः नास्त्येव इति प्रश्नः आयाति। तदा सिद्धान्ती ब्रूते तत्र दृष्टान्तस्थले शुक्तिरजतस्थले इदमंशः कल्पितो न भवति। इदमंशः तत्रैव अस्ति। तत्रैव वर्तमानः इदमंशः अध्यासे प्रतीयते, रजतसामानाधिकरण्येन प्रतीयते। किन्तु तद्वैलक्षण्येन स्वप्ने अयं गजः इति प्रतीतौ इदमंशोऽपि कल्पित एव भवति इति विशेषः। स्वप्ने तु गजः इत्याकारवत् यथा गजः इत्ययम् आकारः स्वप्ने कल्प्यते, तथैव अयम् इत्याकारोऽपि इदमाकारः अयम् इत्याकारोऽपि कल्प्यते एव। आकारद्वयम् अपि तत्र कल्पितमेव भवति। अत्र अपरः चोद्यो भवितुमर्हति, अपरं चोद्यं भवितुमर्हति। रजतस्थले शुक्तिरजतस्थले यदा रजतं ज्ञानेन बाधितं भवति, तदा तत्र इदमंशस्तथैव तिष्ठति। इदमंशः सामान्यांशस्तथैव तिष्ठति इति कृत्वा शुक्तिरजतस्थले बाधसमये शून्यताप्रसक्तिर्नास्ति। तत्र अयमंशः तिष्ठति, इदमंशः तिष्ठति, कश्चन अंशः तथैव तिष्ठति इति कृत्वा तत्र शून्यवादप्रसङ्गो नास्ति। किन्तु अत्र स्वाप्नाध्यासे अयं गजः इत्यत्र यदि अंशद्वयम् अपि कल्पितम्, अयमंशः अपि कल्पितः,
गजः इत्यंशोऽपि कल्पितः तर्हि बाधसमये अंशयोः बाधो भवति। अंशद्वयस्यापि कल्पितत्वात् अंशद्वयस्यापि बाधो भवति। यदि अंशद्वयस्यापि बाधः भवति तर्हि तत्र किम् अवशिष्यते? किमपि नावशिष्यते। यदि किमपि नावशिष्यते तर्हि शून्यवादप्रसङ्गः स्यात् इति पूर्वपक्षी ब्रूयात्। तत्र सिद्धान्ती ब्रूते यद्यपि आकारद्वयम् अपि कल्पितं तस्माद् आकारद्वयस्यापि बाधो भवति, तथापि शून्यवादप्रसक्तिर्नास्ति। कस्मादिति चेत् तत्र चैतन्यम् अस्ति खलु, अधिष्ठानभूतं चैतन्यम् अबाधितं तिष्ठति इति कृत्वा शून्यवादप्रसक्तिर्नास्ति। उभयाकारबाधे अपि यद्यपि अयमाकारस्य इदमाकारस्य गजाकारस्य उभयोः अपि आकारयोः बाधः भवति, तथापि अधिष्ठानीभूतचैतन्याबाधात् तत्र अधिष्ठानीभूतं यच्चैतन्यं वर्तते तस्य बाधो न भवति। तत्तु सत्यमेव तिष्ठति, अबाधितमेव तिष्ठति इति कृत्वा न शून्यवादप्रसङ्गः। तत्र शून्यवादप्रसङ्गो नास्ति। उभयोरप्याकारयोः कल्पितत्वे अभ्युपगम्यमानेऽपि शून्यवादप्रसङ्गो नास्ति। अपि च अत्र अन्यदपि किञ्चिदाचार्यैरुच्यते। वस्तुतः केषाञ्चिन्नये संक्षेपशारीरकादीनां नये सर्वज्ञात्ममुन्यादीनां नये इदं रजतम् इत्यत्र तत्रापि अंशद्वयं कल्पितमेवास्ति। तत्र प्रायः वयं किं वदामः, रजतांशः कल्पितः इति। किन्तु सर्वज्ञात्ममुनिनः ब्रुवन्ति तत्र इदमंशोऽपि कल्पितः एव इति। जाग्रद्दशायाम् अपि शुक्तीदङ्कारविलक्षणस्य प्रातीतिकस्यैव रजतेदङ्कारस्य भानाभ्युपगमाच्च अध्यस्तमेव हि परिस्फुरति भ्रमेषु इति न्यायात्। जाग्रद्दशायाम् अपि यदा रजतादिभ्रमो भवति तत्र शुक्तीदङ्कारविलक्षणस्य शुक्तौ यः इदमंशः वर्तते, शुक्तौ यः इदङ्कारो वर्तते, तदिदमंशविलक्षणस्य प्रातीतिकस्य एव इदमंशस्य रजतेदङ्कारस्य रजतेन सह सामानाधिकरण्येन यः इदङ्कारः भाति, यः इदङ्कारः प्रतीयते अयं रजतमिति, सः इदङ्कारः अन्यः एव, न तु शुक्तौ वर्तमानः इदङ्कारः। अन्यः एव प्रातीतिकः इदङ्कारः रजते भाति इति सर्वज्ञात्ममुन्यादिभिः अभ्युपगम्यते। तत्र तैः कश्चन नियमः आश्रीयते। सः नियमः कः इति चेत् अध्यस्तमेव हि परिस्फुरति भ्रमेषु इति न्यायात्। भ्रमेषु यद्यत् प्रतीयते, अध्यासे यः यः अंशः प्रतीयते, यः यः आकारः प्रतीयते, स सर्वोऽप्याकारः अध्यस्तः एव इति तेषां नियमः।
इदं संक्षेपशारीरके वर्तते। अध्यस्तमेव हि परिस्फुरति भ्रमेषु इति। भ्रमेषु प्रतीयमानं सर्वमपि अध्यस्तमेव इत्युक्ते तत्र इदं रजतम् इत्यत्र प्रतीयमानः सर्वोऽप्यंशः भ्रमः एव, अध्यस्तः एव। इदमंशोऽप्यध्यस्तः, रजतांशोऽप्यध्यस्तः। तत्र यः इदमंशः प्रतीयते सः वस्तुतः शुक्तौ वर्तमानः इदमंशः न, शुक्त्यंशविलक्षणतया अन्यः एव इदमंशः रजते कल्पितो भवति। अन्यथा रजतेन शुक्तौ यः इदमंशो वर्तते तस्य रजतेन सह संसर्गः नास्ति। रजतं तु कल्पितं खलु, कल्पितेन सह तत्र वर्तमानस्य वास्तवस्य इदमंशस्य संसर्गो न भवितुमर्हति इति कृत्वा तत्र अन्यः एव इदमंशः तैः कल्प्यते इति तेषां नयः। तस्मात् तेषां नये कोऽपि दोषः नास्ति। तत्र अयं गजः इत्यत्र अंशद्वयस्यापि कल्पितत्वे कोऽपि दोषः नास्ति। कुतः? सर्वज्ञात्ममुन्यादिभिः जाग्रदवस्थायाम् इदं रजतम् इत्यादिषु भ्रमेषु अपि अंशद्वयस्यापि कल्पितत्वम् अभ्युपगच्छन्ति सर्वज्ञात्ममुन्यादयः। तस्मात् तेषां नये अयं गजः इत्यत्र स्वप्नाध्यासे उभयोरप्यंशयोः कल्पितत्वाभ्युपगमे कोऽपि दोषः नास्ति। किन्तु अस्माकं वेदान्तिनामेव केषाञ्चिन्मते तथा नास्ति। वस्तुतः शुक्तौ इदमंशः, शुक्तौ वर्तमानः एव इदमंशः रजते भाति इति कैश्चिदन्यैरभ्युपगम्यते। तेषां मतम् इदानीम् आचार्यैरुल्लिख्यते। तत् अग्रिमे अवसरे द्रक्ष्यामः। ओम तत्सत्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।